नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। वक्रतुंड महाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। धर्मकृद्धर्मी सदसच्छरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिस्तत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः अम्भो निधिरनन्दात्मा महादतिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वदमादिहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गदिसत्तमः सुधन्वा खण्डपरशुः
खण्डपरशुः सुधन्वाघण्टपरशुः सुतन्वागण्डपरशुः सुतन्वाकण्डपरशुः दारुणः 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 द्रविणप्रदः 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 दारुणो द्रविणप्रदः दारुणो द्रविणप्रदः द्रविणप्रदः Okay. सुधन्वाघण्टपरशुः दारुणो द्रविणप्रदः दारुणो द्रविणप्रदः दारुणो द्रविणप्रदः सुधन्वाघण्टपरशुर्दारुणो द्रविणप्रदः सुधन्वाकण्डपरशुर्दारुणो द्रविणप्रदः सुधन्वाकण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक् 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 सर्वदृग्व्यासः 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 दिवस्पृक् सर्वदृग्व्यासः दिवस्पृक् सर्वदृग्व्यासः दिवस्पृक् सर्वदृग्व्यासः वाचस्पतिरयो निजः वाचस्पतिरयो निजः वाचस्पतिरयो निजः सिंगल वर्ड है वाचस्पति ही अयो निजः देवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः देवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः देवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामाः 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 सामगः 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 सामः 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 त्रिसामा सामगः सामः त्रिसामा सामः सामः त्रिसामा सामः सामः निर्वाणम् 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 भेषजम् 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 भिषक् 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 निर्वाणम् भेषजम् भिषक् निर्वाणम् भेषजम् भिषक् निर्वाणम् भेषजम् भिषक् त्रिसामा सामगः सामनिर्वाणम् भेषजम् भिषक् त्रिसामा सामगः सामनिर्वाणम् भेषजम् भिषक् त्रिसामा
Sannyasakrit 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 Shamaha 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 Shantaha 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 Sannyasakrit Shamah Shantaha Sannyasakrit Shamah Shantaha Sannyasakrit Shamah Shantaha. And the Sannyasakrit Shamaha becomes Chama. Yeah, that combination. Krit Chama. So then it is Krit Chamaha Shantaha. So then the Maha will not be pronounced. Sannyasakrit Shamah Shantaha. Sannyasakrit Shamah Shantaha Sannyasakrit Shamah Shantaha Nirchtha Nishtha Nishtha Shantihi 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 Parayanam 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 Nishtha Shantif Parayanam Nishtha Shanti Parayanam Nishtha Shanti Parayanam Sannyasakrit Shamah Shanto Nishtha Shantif Parayanam Sannyasakrit Shamah Shanto Nishtha Shanti Parayanam Sannyasakrit Shamah Shanto Nishtha Shanti Parayanam Shubhangaha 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 Shandidaha Shantidaha Shantidaha Srashta Shrashta Shrashta Shubhangas Shandidas Srashta Shubhanga Shantida Shrashta Shubhanga Shantida Shrashta Kumudaha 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 Kuvaleshayaha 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 Kumudak Kuvaleshayaha Kumudak Kuvaleshayaha Kumudak Kuvaleshayaha Shubhangas Shandidas Srashta Kumudak Kuvaleshayaha Shubhanga Shantida Shrashta Kumudak Kuvaleshayaha Shubhanga Shantida Shrashta Kumudak Kuvaleshayaha Gohitaha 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 Gopatihi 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 Gopta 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 Gohito Gopatir Gopta Gohito Gopatir Gopta Gohito Gopatir Gopta Vrishabhakshaha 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 Vrishapriyaha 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 Vrishabhaksho Vrishapriyaha Vrishabhaksho Vrishapriyaha Vrishabhaksho Vrishapriyaha Gohito Gopatir Gopta Vrishabhaksho Vrishapriyaha Gohito Gopatir Gopta Vrishabhaksho Vrishapriyaha Gohito Gopatir Gopta Vrishabhaksho Vrishapriyaha Anivarti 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 Nivritti
nivrittatma. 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 The ta is double. Nivrittatma. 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 Anivarti nivrittatma. Anivarti nivrittatma. Anivarti nivrittatma. Samkshepta. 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 Kshemakrit. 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 Shivaha. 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 So here also Kshemakrit, then Shiva. Ta changes when the Sha comes, it becomes Shivaha. Yeah. Samkshepta Kshemakrit Shivaha. Samkshepta Kshemakrit Shivaha. Samkshepta Kshemakrit Shivaha. Anivarti nivrittatma samkshepta Kshemakrit Shivaha. Anivarti nivrittatma samkshepta kshemakrit shivaha. Anivarti nivrittatma samkshepta kshemakrit shivaha. Srivatsavakshaha. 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 Srivasaha. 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 Srivatsavaksha Srivasaha. Srivatsavaksha Srivasaha. Srivatsavaksha Srivasaha. Sripatihi. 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 Srimatambaraha. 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 Sripatis Srimatambaraha. Sripati Srimatambaraha. Sripati Srimatambaraha. Sripati along it pranna. Sripatis Srimatambaraha. Sripatis Srimatambaraha. Sripati Srimatambaraha. Sripati Srimatambaraha. Srivatsavaksha Srivasa Sripatis Srimatambaraha. Srivatsavaksha Srivasa Sripati Srimatambaraha. Srivatsavaksha Srivasa Sripati Srimatambaraha. Sridaha. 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 Srishaha. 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 Srinivasaha. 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 Sridas Srishas Srinivasaha. Sridas Srishas Srinivasaha. Sridas Srishas Srinivasaha. Srinidhihi. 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 Srivibhavanaha. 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 Srinidhis Srivibhavanaha. Srinidhi Srivibhavanaha. Srinidhi Srivibhavanaha. Sridas Srishas Srinivasas Srinidhis Srivibhavanaha. Sridas Sridas Srinivasas Srinidhi Srivibhavanaha. Sridas Sridas Srinivasas Srinidhi Srivibhavanaha. Sridharaha. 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 Srikaraha. Srikaraha. Srikaraha.
श्रेयः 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 श्रीधर श्रीकर श्रेयः श्रीधर श्रीकर श्रेयः श्रीधर श्रीकर श्रेयः श्रीमान् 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 लोकत्रयाश्रयः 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 श्रीमान् लोकत्रयाश्रयः श्रीमान् लोकत्रयाश्रयः श्रीमान् लोकत्रयाश्रयः Chalala Srimam Lokan போட்டிருக்கோம். So that is correct also. Combination vartha Sriman Loka Srimam Loka, it will be pronounced like that. Yeah. Sridhara Srikara Shreyas Sriman Lokatrayasrayah श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः 61 Avanya सुधन्वा खंड परशुर्दारुणो द्रविण प्रदः Good. दिवस्पृक् सर्वदिव्यासो वाचस्पतिरयो निजः वाचस्पतिरयो निजः निर्वाणं देशजं विशत् कृच्छमशान्तो Good. शुभाङ्गशान्तिदश्रष्टा कुमुदकुवलेशयः कोकिलो कोपभिर्गोक्ता वृषभाशो वृषप्रियः अनिवर्ती निवृत्तात्मा संकषेप्ता Sankala Samshepta, the Kasha combination Sanshepta संक्षिप्ता क्षेम कृच्छिवः Good. श्रीवत्सवक्षा श्रीवास श्रीपति Sripati Srimatamvarah श्रीपति श्रीमतांवरः श्रीधर First is only Srida Srida श्रीनिवास श्रीनिधि श्रीदिभावनः श्रीधर श्रीकर श्रेयस श्रीमान् लोकत्रयाश्रयः Very good. Idla confusion varla illa and Sri varthanala first let's only Srida, next is second line la Sridhara varum. Swakshaha Swangaha Shatanandaha Swakshaswangashatanandaha Nandihi Jyotirganeshwaraha Nandir Jyotirganeshwaraha
नन्दिर्ज्योतिर्गणेश्वरः स्वच्छस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः स्वच्छस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः स्वच्छस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा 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 अविधेयात्मा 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 विजितात्मा विधेयात्मा विजितात्मा विधेयात्मा विजितात्मा विधेयात्मा सत्कीर्तिः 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 छिन्नसंशयः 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 सत्कीर्तिश्छिन्नसंशयः सत्कीर्तिश्चिन्नसंशयः सत्कीर्तिश्चिन्नसंशयः cha should be cha, yeah, double cha. Otherwise it will become chinna samshaya. Yeah? Chinna means no samshaya. Yeah, it is samshaya is gone. Vijitatma vidheyatma satkirtischinna samshayaha. विदितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः विदितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्णः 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 सर्वतश्चक्षुः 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 उदीर्णः सर्वतश्चक्षुः उदीर्णः सर्वतश्चक्षुः उदीर्णः सर्वतश्चक्षुः अनीशः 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 शाश्वतस्थिरः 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 अनीशः शाश्वतस्थिरः अनीशः शाश्वतस्थिरः अनीशः शाश्वतस्थिरः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः. There we cannot split. It becomes chakshurani, sarvadaschakshuranishaha. Yeah. Sarvadaschakshurani. Angavaram. Udirna sarvadaschakshuranisha shashvatastiraha. उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयः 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 भूषणः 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 भूतिः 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 भूषयो भूषणो भूतिः भूषयो भूषणो भूतिः भूषयो भूषणो भूतिः विशोकः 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 शोकनाशनः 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 विशोकशोकनाशनः विशोकशोकनाशनः
विशोकशोकनाशनः भूषयो भूषणो भूतिर्विशोकशोकनाशनः भूषयो भूषणो भूतिर्विशोकशोकनाशनः भूषयो भूषणो भूतिर्विशोकशोकनाशनः. So here also bhutihi ganji vishoka comes what is bhutir vishoka shokanasana. Yeah, and the ra will be added between bhutihi and vishoka. Bhutir vishoka shokanasana. Vishoka Archishman Architaha Kumbhaha Archishman Archita Kumbhaha Vishuddhatma Vishodhanaha Vishuddhatma Vishodhanaha Archishman Archita Kumbho Vishuddhatma Vishodhanaha Vishuddhatma, yeah? Vishuddha Atma, Vishuddhatma. Aniruddhaha Apratirataha Aniruddho Pratirataha Again the A will not come. That A will become the elongation. Aniruddho Pratirataha. Yeah? Pradyumnaha Amita Vikramaha. So here also the A will go out. Yeah? Pradyumno Mita Vikramaha. Aniruddho Pratiratha Pradyumno Mita Vikramaha. Anga slight and the pa vartanala, the pa sound should come. Aniruddho Pratiratha Pradyumno Mita Vikramaha. Kalaneminiha Viraha Kalaneminiha Viraha Shaurihi Shurajaneshwaraha
शौरिशूरजनेश्वरः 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 कालनेमिनिः वीरः शौरिशूरजनेश्वरः कालनेमिनिः वीरः शौरिशूरजनेश्वरः कालनेमिनिः वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकात्मा त्रिलोकात्मा. any doubt there? கொஞ்சம் டிஃபரெண்டா போட்டுருக்கோம். எது? எங்களோட இதுல வீர இல்ல. கால நேம நிஹா ஷௌரி சூர சூர ஜனேஸ்வரர். ரெண்டு வாட்டி சொன்னோம். ஓ ரெண்டு வாட்டி சூர வந்திருக்கா? Oh, that's also I mean வீர சௌரிஹி சூர சௌரி அது வீர വീരഹാവരം അത് കഴിഞ്ഞ് ശൗരിഹി ശൂരജനേശ്വരൻ. All different names indicating same thing. Trilokatma त्रिलोकात्मा त्रिलोकात्मा Trilokeshah त्रिलोकेशः त्रिलोकेशः Trilokatma Trilokeshah त्रिलोकात्मा त्रिलोकेशः त्रिलोकात्मा त्रिलोकेशः Keshavah केशवः केशवः Keshiha केशिहा केशिहा Harihi हरिः हरिः Keshavakeshiha Harihi केशवकेशिहा हरिः केशवकेशिहा हरिः Trilokatma Trilokeshak Keshavakeshiha Harihi त्रिलोकात्मा त्रिलोकेश केशवकेशिहा हरिः त्रिलोकात्मा त्रिलोकेश केशवकेशिहा हरिः Kamadevah कामदेवः कामदेवः Kamapalah कामपालः कामपालः Kamadevak Kamapalah कामदेव कामपालः कामदेव कामपालः Kami कामी कामी Kantah कान्तः कान्तः Kritagamah कृतागमः कृतागमः Kami Kantak Kritagamah कामी कान्तकृतागमः कामी कान्तकृतागमः Kamadevak Kamapalak Kami Kantak Kritagamah कामदेव कामपालक कामी कान्तकृतागमः कामदेव कामपालक कामी कान्तकृतागमः Anirdeshya Vapuh अनिर्देश्य वपुः अनिर्देश्य वपुः Vishnuh विष्णुः विष्णुः Anirdeshya Vapurvishnuh अनिर्देश्य वपुर्विष्णुः अनिर्देश्य वपुर्विष्णुः Virah वीरः
वीरः वीरः अनन्तः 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 धनञ्जयः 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 वीरो नन्दो धनञ्जयः वीरो नन्दो धनञ्जयः वीरो नन्दो धनञ्जयः अनिर्देश्य वपुर्विष्णुर्वीरो नन्दो धनञ्जयः अनिर्देश्य वपुर्विष्णु वीरो नन्दो धनञ्जयः अनिर्देश्य वपुर्विष्णु वीरो नन्दो धनञ्जयः 66 स्वक्षस्वङ्गशतानन्दनन्दिर्ज्योतिर्गणेश्वरः. Good. Only the first part is Shatanando Varnam. Okay. Swakshasvangashatanando. Now when it is combined, it becomes Shatanando. विजितात्मा विधेयात्मा Vijitatma Vidheyatma विजितात्मा विधेयात्मा सत्कीर्तिश्चन् छिन्न संशयः संशयः it should be combined. Udirna sarvataschakshuranisha Anga stop, you should not stop there. Chakshuranisha undur. Then Chakshuhu and Ranisha will not come. Chakshuranisha. Chakshuranisha. Bhushayo bhushano bhutirvishokashokanasanah. Right. अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोदनः अनिरुद्धो प्रधिरथः प्रद्युम् Avanya. कालनेमिनिः वीर शौरी शूरजनीश्वरः. शौरिशूरजनीश्वरः. शौरिशूरजनीश्वरः. त्रिलोकात्मा त्रिलोकेश केशव केशिहां हरिः केशिहा हरिः. केशिहा हरिः कामदेव कामबालकामी कान्तकृतागमः अनिर्देश वपुर्विष्णु वीरो नन्दो धनञ्जयः. अनिर्देश्य वपुर्विष्णुर्वीरो. We will chant together from 61 to 70. सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्यासो वाचस्पतिरयो निजः त्रिसामासामगत्कामनिर्वाणं भेषजं वृषभ संन्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदस्रष्टः कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः
अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छ्रगः श्रीवत्सः श्रीवास श्रीपदि श्रीमताम्बरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्कीर्तिर्जिन्न संशयः उदीर्ण सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः विशुद्धात्मा विशोधनः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो निरविक्रमः कालनेमि वीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्यः विष्णुर्वीरो नन्दो धनञ्जयः. Any other doubt the previous one? ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ श्रीगुरुभ्यो नमः. हरिः ॐ.